वेदवाणी प्रवर्तये। हरि ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे पदो मम अहमजानि गर्भधमा त्वमजासि गर्भधम् ओम गायत्री त्रिशुभजगत्यनुष्टुपन्त्या सह बृहत्षिः कक्षूचिभिः शाम्यान्तदवा द्विपदाजाश्च चतुर्पदा त्रिपदाजाश्च षट्पदाः विखण्डाजाश्च चन्दाः सूचिभिः शाम्यान्तदवा सह सोमाः सह छन्ददावृतः सह प्रेमारेखयः सप्तदेव्याः पूर्वे काम्पन्तामनुदृशधीरा अन्नवालेभिरे रथ्यो नरस्मिन्ना ॐ त्यजाग्रतो दूरमुदैति दैवन्तदुसुदैवैति दूरङ्गमञ्ज्योतिकां ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पं सुजेन कर्माण्यापशो मनीकिडोदने गणवन्ति विदधे कुधीराः जतपूर्वं जचमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पं सुजत्प्रज्ञानमुदचेत धरति च ज्योतिरन्तर्मुदं प्रजासु जिस्मान्नरिते किञ्चन कृमक्रियते तन्मे मनः शिवसङ्कल्पं सुजेनेदं भूतं भुवनं भविगत्परिगहितममृतेन सर्वं जेन जिग्नस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पं सुदुष्मिन्नजः सामदजुगुषिस्म प्रतिष्ठिता रत्नाभाविवाराः जिस्मिश्चितगुरु सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पं सुखारति रसान्यो जन्मानुज्ञाने नीयते भीषुभिर्वाजिनैव हृत्प्रतिरञ्जविष्णं तन्मे मनः शिवसङ्कल्पं हरि ओम सहस्रशीलिका भृगा सहस्राक्षा सहस्रपादा सभौमिकं सर्वादिस्प्रदात्रतिशतसाङ्गुलम् पुरुष एवेदको सर्वं च भूतं च भाव्यं माउदामृतसानो जदन्नेनातिरोहति एतावांश महिमादो जायाश्च पुरुगापादो विश्वाभि भूतानि त्रिपादशां प्रथम दिवि त्रिपादूर्धौ दैत पुरुगापादो सेह भवत्पुनः ततो विकं विक्रमशासनानसने भीततो विराट जायत विराजो अधिपूर्वाजातो यदिजय पश्चात् भूमिमदो पुरः तस्मात् जिज्ञास बहुतः संभृतं प्रगदाज्यम्मा वसोस्तौ चक्रे वायव्यानारण्याग्याम्यश्चदे तस्मात् जिज्ञास बहुधा ऋचः कामानि जिग्निरे छन्दाकुश जिग्निरे तस्मात् त्यज तस्मात् त्यजायतः तस्मात् जायन्त च केशो भयादतः गावो हजग्निरे तस्मात् जाता जावयः तं तन्नम्बरैः प्रोचन् पुरुगं जातमग्रतः तेन देवा जयन्त साध्यारिकैश्च जितपुरुगं यदधूकमिदभ्यकल्पयन्नामुकं किं शर्जित् किं बाहु किमो रूपादौ चेते ब्राह्मणौ शमगमासीत् बाहुराजन्यः कृतः उरु तदस्यद्वैश्यः पृथ्व्याकुशूद्रो जायत चन्द्रमा मनसो जातक्षोरो सूर्यो जायत श्रोत्राद्वैश्यप्राणशमुखादिनिरजायत नाभ्यासीदन्तर्षकुंसिष्ठो देवो संवर्धतात् पृथिव्यां भूमि दिशा श्रोत्रान् तथा लोकान् कल्पयन्नादिपुरुषेण अभिका देवादिनमतन्वतः वसन्तोष्यासि दाज्यं ग्रीकमयि महाशरद्भिः सप्ताचा सन्नपर्धा स्त्री सप्तसमदाः कृताः देवादिनन्दन्मानावदनं पुरुगं वसुम्मा जग्नेन जङ्गमय दन्तदेवस्थानि धर्माणि प्रथमान्यासन्ना देहनाकं महिमानः स्वतन्त्रचित्रपूर्वे शाद्याः सन्ति देवाः दिव्याः संवृतः पृथिवीरसा विश्वकर्मणः क्षमोर्धताग्रेतस्य तस्याभितद्रूपमेति तन्वर्तिष्य देवतमाजानमग्रवेदाहमेदं पुरुगं महन्तमादित्यवरडन्तं सा पुरस्तात् तमेव विदित्वाति मृत्युमेति नान्यः बन्धा विद्यते यनाया प्रजापतिशरतिगर्भे अन्तर्जायमानो बहुधा विजायते इति सजोनिं परिपश्यन्ति हेरासस्मिन् तत्तुर्भुवनानि विश्वा जो देवेभ्यः त्वदीजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्महे रुचं ब्राह्मञ्जन्यं त्वदेवाग्रे तदुर्वर्णादिस्त्वैवं ब्राह्मणो विद्यते स देवा सन्पसे श्रीशते रश्मिश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्याप्तं आश्रन्निगाढा मुम्मैगाढा सर्वलोकं मैगाढा हरि ओम सुजानो भृगवो न भीमो घना घना चौबडशरगणीनां संक्रन्दनो निमिष एकवीरः सद्गुसेना च साग्निन्द्रः संक्रन्दनेन निमिषेण जिष्णुना जुत्कारेण दुष्यमनेन दुष्णुना तदिन्द्रेण जयतस्य साधुं जुधो नरैकोस्तेन विष्टासायकोस्तैः सनिगङ्गी विरवसि सगुष्टा सयुधेन्द्रो गणेन सगुसुष्टादिसोमपा बाहु सदिव्रधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीयारदेन रक्षोहन्त्राम् अपवादमानः प्रवचन् सेनाः ब्रह्मणोदिधाजेन शुकनित्यवितारतानां बलविन्यस्तविरः प्रवीरः सास्मान् बाजीशामानग्रह विवीरो विसत्वा सहोदा चैत्रमिन्द्ररथमातिष्ठगोविद गोत्रविदं गोविदं वज्रबाहुन्तेन्दं ब्राह्मणं तमोजसाय मगुसजातानो वीरे ध्वमिन्द्रगो सखायो अनुसगुरभुदं माभिगोत्राणि सहसा गाहमानो दयो वीरः सतमन्युरिन्द्रः दुशमनः प्रतनाकालजिदेवस्माकगुसेन उत्प्रस्यन्द्रासन्नेता बृहस्पति दक्षिणादिनः पुरहेतु सोमः देवसेनानाम् अभिव्यजतीनां जयन्तीनां मरुतो जन्तो ब्रह्मेन्द्रस्य पृष्ठोर्णस्य राज्ञादित्यानां मर्ता गुसर्थौ ब्रह्म महामनसम्भुवनचमानां घोघो देवानां जयन्ता वानां घोको देवानां जयमुदस्ताता उद्धरिकया मुखन्नादिधानि सुतानां मामकानां मनागुसियुद्वित्रहन्वादिनां निर्दथानां जयतां जन्तुघोगास्माकमिन्द्रः स्मरते कुध्वजय कुध्माकञ्जालिकावस्था जयन्तोऽस्माकं वीरा उत्तरे भवन्तु स्माउ देवावता हवेको अमेकाञ्चम्पुतां प्रतिलोभयन्ति ग्रहाणाङ्गान्नपे परेहि अभिप्रेहि नितः सुशोकैरन्धे मित्रास्तमसा सजन्तां मावसृष्टा परापदा सर्वविभृम्भसद्गुते गच्छामि मित्रान् प्राप्तिजा मामिकान् कञ्चनोचिकः
प्रेता जीवता नरेन्द्रो वह सर्वमजचतुरावः सन्तु वाहवनाकृत्या जता सदा सौजासेना परुतः परेखामि वेदिनो ओजसात् प्रभमानाताङ्गुहततमसपुरुते न ददामि अन्यो अन्यन्न जानन्ना द्रवाणाः संपतन्ति कुमारभिषिका इव तन्नेन्द्रो बृहस्पतिरन्ते सर्वमजचतो विश्वाः सर्वमजच्युतो मर्माणिते वर्मणाक्षादयामि सोमस्वाराजा मृतेनानुवस्तामा उरोर्पतिजो वर्षते करणोतु जयन्तं त्वानु देवामयन्तु हरि ओं मा विभ्राजयत्योतु सौम्यं मध्वायन्यापदावविहुतं मा भारतजूतोजो विदत्ता चिन्मना प्रजाः पुभोगपुरुधा विराजति उदित्यं जातवेदसन्देवं वहन्ति केतवः दशविश्वाय सूर्यं मा धेना पावकृष्णपुरन्यन्तञ्जनानुतं वर्णपशसि देव्यवधुर्युवागतगुरतेन सूर्यध्वज मुतवादिनकुं समञ्जादेदं वृत्नदायम्बेन सिद्रं देवामानां मातं वृत्नदा पूर्वदा विश्वदेवता ज्येष्ठदातिं परैकदुःसुविदं मा प्रतीचीनं ब्रजनन्दोहसे धनिमासं जयन्तमनियासुवर्धसे अम्बेन शोधे कृष्णग्रह ज्योतिजराय विश्वविमाने मवगुं सङ्गमे सुसुन्न विपिरि विप्रमदे वीर्यन्ति चितं देवानां मधुगादनीकं चक्षुरुति सर्ववर्णशाखेः अपराध्याभावृतवेयन्तरिचगुरुजात्मा जगतसुवचानायिडा विर्विदते सुससिन विश्वानरा सविता देवयेतोऽपि यथा जुवानो मत्सदानो विश्वं जगत् विविधवेमनिकालदित्यक्षुत्राहन्नुदागा अभिसृज्य सर्वन्तदिन्द्रते वसे तरडे विश्वधर सदज्योतिष्कदशिविश्वमाभासिरोचनं मासत्सूर्यस्य देवत्वं तन्महितो मध्याकटोर्वितदगुणगञ्जभाराय देवदेवतहरितः शादस्तादात्री वासतं ते शिवशैतन्मित्रस्य वरुणशाभिषे सूर्योरूपं कृते देवरूपस्ते अनन्तमन्यदुदस्य पाजाकृष्णमन्धरिता संवरन्ति वृणमः असि सूर्यवडद्यमः असि महस्ते सतो महिमा पनिषदे ध्यादेव महावसि वृषूर्जसोसा महावसि सत्रदेव महावसि मन्ना देवानां सूर्यः पुरोहितो विजयति तदाभ्यां श्रायन्तयो सूर्यं विश्वेदिन्द्रस्य भक्षतभ्वसोनिजाते जनमाना ओजसा स्मृतिभागा नदी हिमालय देवा उदिता सूर्यशनिरगुं हसा विव्रता निरवध्याता तन्नो मित्रो भरुडो मामहन्तमदितेः सिन्धो पृथिवी उददेवो कृष्णेन रस्सा वर्तमानो निवेशयन्नं मृतमर्त्यञ्च हिरण्येन शवितारतेन देवो जाति भुवनानि पश्यन् हरि ओं मा भूर्भुवः श्वः नमस्ते रुद्रमन्यवदोदैकवे नमः बाहुव्यमुदरे नमः जाते रुद्रशिवा तनो रघोर पापकाशिने तयानस्तनो सन्तमया गिरिसन्ताभिषाकसे हे जामि गुङ्गिरिसन्ताः च विवृकृतवे शिवाङ्गिरि तथा कुर्मा हुकुंसे हे भृगं जगदा शिवेन पश्चाद्वागिरि साक्षात् वदामसे जतानः सर्वे जगदश्वगु सुमना सदा दिवो च दिवक्ता प्रथमोदेभ्यो विगकः अयुष्य सर्वाण्यं मेह सर्वास्य जातु धान्यो धराचि हे परासुव असौ जिस्ताम्रवरुडो वृषमङ्गलः जय चैन गुरुद्राभितो जिताः शास्त्रसो वैका गुहेडै मेह सौजो वसपति नीलग्रीवो विलोहिता उदयनं गोपादशन्नदशन्नदरा नादशन्नदहार्जः सदशोमृडयति नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके दौजे शिशुवानो हन्तेभ्यो करणमः प्रमुञ्च धन्वानस्तमभ्यो राज्ञोर्धामः जस्य देहस्तैगवा पराता भगवो विजन्धनो कवर्तिनो विशल्यो बाणबाहुदाने सन्नस्य जायगवा भृस्य निगङ्गति जाते हेतिर्मेढुषमस्ते भूवदे धनो तयास्मान् विश्वदश्मया परिभुजा परिते धनो हेतिर्स्मान् बेडक्तु विश्वदातौ जगत्सितावार्यस्मान् निदेहितमावत्ते धनुषगु सहस्राक्षसते गुदे निश्चतध्यानं मुखाशिवो मानवक्षतमोदमानवक्षतं मानवधे पितरं मोदमातरं मानः प्रियास्तनो रुद्रलीलिकामानसोगेतनय मानहैमानो गोकमानो श्रेयगुरीलिकामानो भीरान्तरभामिनो वधिराविकं हवमहे नमो हिरण्यवाहवे सेनाने दिशांचपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सपिञ्जरादिवीपदे पदीनां पतये नमो नमः हरिकेशायोपवीतिने पुष्टानां पतये नमो नमः वृषाय व्याधिनां पतये नमो नमः भावसे तेजकां पतये नमो नमः रुद्राय तथाय क्षेत्राणां पतये नमो नमः सूताय हन्तेवराणां पतये नमो नमः रोहिताय सपदे विशालानां पतये नमो नमः भुवन्ते वारिस्ताय उगदीनां पतये नमो नमः मंत्रिणे वाणिज्य कृष्णानां पतये नमो नमः उजय गोगाय कृतते पदीनां पतये नमो नमः कृष्णाय दया धावते स्वानां पतये नमो नमः सामानाय व्याधिनाभ्याधिनीनां पतये नमो नमः निकंगले कुवारतेनां पतये नमो नमः निचेरे परिचाय रण्यानां पतये नमो नमः वंचते परिवंचते स्थायुनां पतये नमो निकंगले ईकुधिपते तस्कराणां पतये नमो नमः सिकाभ्यो जिगाभ्यो सुदिवो श्रतां पतये नमो नमः सिमध्यो निकंच विग्रन्थानां पतये नमो नमः उष्णीगिरिचराय कुलञ्चानां पतये नमो विकुमध्यो धन्मानि भिषवो नमो नमः आतन्मानिभ्यः प्रतिदानेभ्यः नमो नमः आयच्छद्भ्यो नमो नमो विसृज्यभ्यो विद्यद्भिषवो नमो नमः सब्भ्यो जागद्भिषवो नमो नमः शयानेभ्यः सीनेभ्यः नमो नमः नमस्तिष्ठद्भ्यो धावद्भिषवो नमो नमः सभाभ्यः सभापतिभ्यो नमो नमः सेभ्यो सपतिभ्यो नमो नमः आभ्यादिनेभ्यः विजयन्तिभ्यो नमो नमः नमः गुणाभित्रगुहतिभ्यो नमो नमः गणेभ्यो गणपतिभ्यो नमो नमः व्रातेभ्यो व्रातपतिभ्यो नमो नमः गस्सेभ्यो गस्पतिभ्यो नमो नमः विरूपेभ्यो विश्वरूपेभ्यो नमो नमः सेनाभ्यः सेनानिभ्यो नमो नमः रथिभ्यो रथेभ्यो नमो नमः चित्रभ्यः संगृहीतभ्यो नमो नमः महद्भ्यो भगेभ्यो नमो नमः नमस्कारेभ्यो नमो नमः कुलालेभ्यः कर्मालेभ्यो नमो नमः निषादेभ्यः कुञ्चिष्टेभ्यो नमो नमः स्वनिभ्यो प्रगयुभ्यो नमो नमः स्वेभ्यो सुभ्यो नमो नमः भवाय च रुद्राय च सर्वाय च सुहृदाय च
नीलग्रीवाय स्थितिगंधाय नमः कपिने च युक्तकेशाय नमः सहस्राक्षाय सद्धन्वने च नमः गिरिशय श्रीविष्टाय च नमो हेष्ठमाय शेखमते च नमः यशवाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्ध्याय सावधे च नमो ज्ञाय च प्रथमाय च नमः आश्वेचादिराय च नमः सिद्ध्याय च सिभ्याय च नमो ऊर्ध्याय च उपसन्याय च नमो नादेयाय च दिव्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगलभाय च नमो जगन्याय च विधन्याय च नमः सौभ्याय च प्रतिसजाय च नमो जाम्याय च सम्याय च नमः श्लोक्याय च उपसन्याय च नमो नमः ऊर्व्याय च कल्याय च नमो वन्याय च क्षयाय च नमः श्रवाय च प्रतिशिवाय च नमः सुभेडाय च सूरताय च सूराय च भेदिने च नमो बिल्विने च कवचिने च नमो वर्मिडे च वरुदिने च नमः सुताय सुतेनाय च नमो दन्तभ्याय च अनन्याय च नमो विष्णवे च ब्रह्मसवे निकंग्रे च एकदिमते नमस्तिक्षिणे वेदिने स्वायुधाय सुधन्वने च नमः नमः सत्याय सत्याय च नमः काट्याय च निप्याय च नमः कुल्याय सरस्याय च नमो नादेयाय च दिव्य वैशंताय च नमः कूप्याय च ओड्याय च नमः विद्युत्याय च तप्याय च मेघ्याय च नमः विद्युत्याय च वर्क्याय च नमः वात्याय च रेख्याय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रोणाय च नमः ताम्राय च नमः संगभे च भुजपतये च नमः उग्राय च भीमाय च नमो ग्रीवधाय च दूरेवधाय च नमो हन्त्रे च हन्यसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयभवाय च नमः शंकराय च मस्कराय च नमः शिवाय च शिवतराय च नमः पाठ्याय च नमः प्रतरणाय च उत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः सियाय च भेन्याय च नमः सिकद्याय च प्रभाट्याय च नमः घूसिलाय च चराय च नमः कपर्दिने च प्रस्थाय च नमः लिन्याय प्रवृत्याय च नमः वृज्याय च नमः वृज्याय च नमः गोष्ठ्याय च नमः तल्प्याय च हृदयज्याय च नमः एक्याय च नमः काट्याय च गह्वरिष्ठाय च नमः सुर्याय च हरित्याय च नमः पाकुसुर्याय च रस्याय च उर्व्याय च नमः उर्व्याय च सूर्याय च नमः पर्णाय च पर्णतदाय च उर्मणाय च विघ्नते च नमः किदते प्रकिदते च नमः इखु कृद्भ्यो धन्वानि भिषवो नमो नमो वाहगिरिभ्यो देवानागुरुदेभ्यो नमो भिक्षुकेभ्यो नमः आनिरतेभ्यः द्रापेयन्दसस्वते दरिद्रनिर्लोहिता आसां प्रजानां मेकां पशूनां मा भेमा रोगोचनः किंचना ममत इमार्द्रा तवसेकप्रदिने शरीराय प्रभरामहे मतिः यथा संसद्विपदे च द्विपदे विश्वं ग्रामे अस्मिन्नादुरम्मा जाते दुरा शिवा तनोः शिवा स्वाहा भेकजी शिवा ऋतुष्या भेकजी तयानो रणजीवसे परिणो ऋतुष्य हेतुपरित्वेकं द्विमधिरघायो अवधिराम घोत्कायमघोस्त्वा तनुख्वामि मेढुषाकाय तनयाय मृडा मेढुषमसि भुवनः सुमना भव प्रमेवेक्षाय धन्निधाय कृतिम्बासना आचरपिनाकं बिभ्रता कहि विघ्नलोहिते नमस्तेस्तु भगवः यस्ते सहस्रगुहेतयस्मन्निबद्धतः सहस्राणि बाहुयस्ते तासामीशानो भगवः पराचीनां मुखाकृतिय संख्याता सहस्राणि जेतत्राधिभूम्याम् तेकागु सहस्रयोजने वधन्वानि तन्मसीन् अस्मिन् महतरन्तरिक्षे भवाधि तेकागु सहस्रयोजने वधन्वानि तन्मसीन् नीलग्रीवाः सिद्धिगण्ठाः देवगुरुद्रौपसिताः तेकागु सहस्रयोजने वधन्वानि तन्मसीन् नीलग्रीवाः सिद्धिगण्ठाः सर्वा अधाक्षमाचराः तेकागु सहस्रयोजने वधन्वानि तन्मसी जय वृक्षकुसुमिञ्जराय नील विलोहिताः तेकागु सहस्रयोजने वधन्वानि तन्मसी जय भूतानां अधिपतयो विशिखा सह कप्रदिनः तेकागु सहस्रयोजने वधन्वानि तन्मसि जय पदाम्पति शैलायर्वदाय युधा तेकागु सहस्रयोजने वधन्वानि तन्मसि जय तीर्थानि प्रदंसिकासानि गंगा तेकागु सहस्रयोजने वधन्वानि तन्मसि जय तीर्थ जय नेगुद्यन्ति पात्रे गोपिवतु जनाना तेकागु सहस्रयोजने वधन्वानि तन्मसि जायिताभंसम भूयाय दिशोर्द्रा वितस्थिरे तेकागु सहस्रयोजने वधन्वानि तन्मसि नमोस्तु हृदेभ्यो जयति विजयकं वर्गमिगमहातेभ्यो दशराचित् दशदशरा दशप्रदीचित् दशोदीचित् दशोद्वाः तेभ्यो नमस्ते नमो वन्दते नमो हृदयन्तु तेजन्ते घोषिष्णो दर्शितमेकान्तं भेदमा नमोस्तु रुद्रेभ्यो जयन्तरिच्छ जय कामवादेकवः तेभ्यो दशराचित् दशदशरा दशप्रतीचित् दशोदीचित् दशोद्वाः तेभ्यो नमस्ते नमो वन्दते नमो हृदयन्तु तेजन्ते घोषिष्णो दर्शितमेकान्तं भेदमा नमोस्तु हृदेभ्यो जय पृथिव्यां जय कामन्नमिकवः तेभ्यो दशराचित् दशदशरा दशप्रतीचित् दशोदीचित् दशोद्वाः तेभ्यो नमस्ते नमो वन्दते नमो हृदयन्तु तेजन्ते घोषिष्णो दर्शितमेकान्तं भेदमा हरि ओम स्वः भुवः भूम वयगो सोमभृतेनो मनस्तनुको विवृतः प्रजावन्तः श्रीमहि एकतेन्द्रभागा सहस्राम्बिकया तञ्जुगस्वाहैकतेन्द्रभागा कुष्णे वसुः अवरुद्रामहि जवदेवन्त्रम्बकं माजधानो वस्यश्रीदधाना श्रेयस्श्रीदधानोऽप्यवसायाता भेगजमस्भेगजङ्गवे स्वायपुरुगाय भेगजम्ब शुभं मेघाय मेघ्यै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमेव वन्धनात् प्रत्योर्मुखी यमामृतात् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनं मा उर्वारुकमेव वन्धनात् हितोमुखी यमामता एतते रुद्रावसन्तेन परमोजवतोदीः अवतन्धन्वाभिनागावसाकृतिवासा हि गुरुजन्नः शिवोतिः त्रायुगं जमदग्नेः पुष्यपुष्यत्रायुगं देवी गुत्रायुगं तन्नो सुत्रायुगं ॐ शिवो नामाशिषोदिते पिता नमस्ते अस्तु मामा हिगो श्रीः निवर्तयाम्यायुगेनाध्याय प्रजननाय राजभोगाय सुप्रजास्त्वाय सुविद्याय हरि ओम वृषभीमश्चतमान्तश्च धुनिशा सा स्वभावश्च भिगुवाच्च विक्षिपाः स्वाहा अग्निगुं हृदये नाशनि गुं हृदयाग्रेण पशुपते कृष्णा हृदयेन भवन् जग्ना सर्वं मादर्शनाभ्याम् ईशानं मन्युनां महादेवमन्तः
परिसुवीनोग्रं देवं पानिशुनाभ्यासिष्ठानो सिंहीनिकोश्याभ्यामाग्रल्लोहितेन मित्रगो सौभृते रुद्रा दौर्भृतेन्द्रं पग्निडेन मरुतबलेन साध्यान् प्रमुदाभवस्य कण्ठगुं रुदिशान्तः परिसुवे महादेवस्य जागर्षर्वस्य वानिष्ठुः वसुपतेः पुरीततलो हरिः ओम् वाजस्य मे प्रसवस्य मे प्रेतिस्य मे प्रसिद्धिस्य मे धीतिस्य मे कृतस्य मे सस्य मे श्लोकस्य मे लोकस्य मे श्रवस्य मे श्रुतिस्य मे ज्योतिष्य मे सस्य मे जिन्नेन कल्पन्तं प्राणस्य मे पानस्य मे व्यानस्य मे स्वस्य मे चित्तं च माधीतं च मे वाक्य मे मनस्य मे चक्षुष मे श्रोत्रं च मे दक्षस्य मे बलं च मे जिन्नेन कल्पन्तं ओजस्य मे सहच मे आत्मा च मे तनुश्च मे सर्व च मे वर्म च मे गानि च मे स्थीनि च मे परुगुक्ति च मे शरीराणि च मे आयुष्य मे जरा च मे जिन्नेन कल्पन्तं ज्येष्ठ्यं च मे आदिपत्यं च मे मन्युष्य मे भामस्य मे मस्य मे भस्य मे जयमा च मे महिमा च मे वनिमा च मे प्रतिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धि च मे जिन्नेन कल्पन्तं सत्यं च मे सिद्धा च मे जगत् च मे धनं च मे विष्णु च मे महा च मे कीड़ा च मे मोद च मे जातं च मे जनिजमानं च मे सुक्तं च मे सुकृतं च मे जिन्नेन कल्पन्तं मारुतं च मे मृतं च मे स्मं च मे नामय च मे जीवाद च मे दीर्घायुत्वं च मे नमितं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे शुद्धं च मे जिन्नेन कल्पन्तं जन्ता च मे धर्ता च मे क्षेम च मे धृति च मे विश्वं च मे महा च मे महस्य मे संबिच मे ज्ञातं च मे सूच मे प्रसूच मे सीरं च मे लयच मे जिन्नेन कल्पन्तं संच मे भयं च विवेकं च मे नुकामस्य मे कामस्य मे सौमनस्य मे भगस्य मे द्रविणं च मे भद्रं च मे श्रेयस्य मे वसीयस्य मे जिस्य मे जिन्नेन कल्पन्तं उक्त मे सुनता च मे पयस्य मे रसस्य मे घृतं च मे मधुच मे संदिश्य मे सपीदिश्य मे गहिश्य मे वृष्टिश्य मे जैत्रं च मे उद्भिद्यं च मे जिन्नेन कल्पन्तं रेश्य मे रायस्य मे पुष्टं च मे पुष्टि च मे विभुज मे प्रभुज मे पूर्ण च मे पूर्णतरं च मे कुयवं च मे छिदं च मे नं च मे क्षुच मे जिन्नेन कल्पन्तं विद्यं च मे वेद्यं च मे भूतं च मे भोग्यं च मे सुखं च मे सुबुद्धिं च मारिद्धं च मारिद्धि च मे क्लृप्ति च मे मति च मे सुमति च मे जिन्नेन कल्पन्तं वीहेश मे जावास मे माका च मे तिलास मे मृतिकास मे खलवास मे प्रियंगवश मे मे श्यामाकाश मे नीवारास मे गोधूमास मे मसूरास मे जिन्नेन कल्पन्तं अस्मास मे मृतिकास मे गिरस मे पर्वतास मे सिकतास मे वनस्पतयश्च मे हिरण्यश्च मे श्यामञ्च मे लोहञ्च मे श्रीशञ्च मे त्रिभुज मे जिन्नेन कल्पन्तं अग्निशमा आपस्य मे भीरुदश्च मे ओकदश्च मे कृष्णपचाश्च मे कृष्णापचाश्च मे ग्राम्याश्च मे पशुवारण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जिन्नेन कल्पन्तं वसुश्च मे वसतिश्च मे कर्म च मे शक्तिश्च मे धर्म च मे हेमा च मे इत्या च मे गतिश्च मे जिन्नेन कल्पन्तं अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूगा च मे इन्द्रश्च मे बृहस्पति च मे इन्द्रश्च मे जिन्नेन कल्पन्तं मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे दादा च मे इन्द्रश्च मे दृष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जिन्नेन कल्पन्तं पृथ्वी च मे इन्द्रश्च मे अन्तरिक्ष च मे इन्द्रश्च मे देवश्च मे इन्द्रश्च मे समास्य मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे जिन्नेन कल्पन्तं अगुसुच मे स्मिताभ्यश्च मे अधिपतिश्च मे उपागुसुच मे त्रजावश्च मे मैत्रावश्च मे मैत्रावरुणश्च मे वयस्विनश्च मे पृथ्वीस्थानश्च मे शुक्रश्च मे मन्थीश्च मे जिन्नेन कल्पन्तं अग्रयश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानश्च मे इन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुतीयश्च मे निष्केवल्यश्च मे सवित्रश्च मे सरस्वतश्च मे पत्नीवतश्च मे आर्योजनश्च मे जिन्नेन कल्पन्तं दृश्यश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलश्च मे द्रावणश्च मे दिगवळे च मे पूतभृश्च मे आधुनीय च मे वेदिश्च मे वर्धिश्च मे वर्धश्च मे सगाकारश्च मे जिन्नेन कल्पन्तं अग्निश्च मे घर्मश्च मे कर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वच्छ मे पृथ्वी च मे दिदिश्च मे दिदिश्च मे देवश्च मे गुलयः सकवर्यो दिशश्च मे जिन्नेन कल्पन्तं वृतं च मारितं च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वृष्टि वेदन् तरी च मे जिन्नेन कल्पन्तं एका च मे त्रिश मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पंचविंशति च मे सप्तविंशति च मे नवविंशति च मे नवविंशति च मे एकत्रिंशति च मे च मे त्रयत्रिंशति च मे जिन्नेन कल्पन्तं चतुर्दश च मे अष्टौ च मे द्वादश च मे घोड़च में विगुसति च मे चतुर्विगुसति च मे चतुर्विगुसति च मे अष्टाविगुसति च मे अष्टाविगुसति च मे द्वात्रिगुसति च मे खट्टिगुसति च मे खट्टिगुसति च मे चत्वारिगुसति च मे चतुश्चत्वारिगुसति च मे चतुश्चत्वारिगुसति च मे अष्टाचत्वारिगुसति च मे जिन्नेन कल्पन्तं त्रिविश्च मे द्वितीयवाक्य में त्रिजौहि च मे पंचावि च मे त्रिवसस्य मे त्रिजसास्य मे त्रिजवाक्य में त्रिजौहि च मे जिन्नेन कल्पन्तं पृष्ठवाक्य में पचमा उच्छा च मे बसा चमारिखवश्च मे वेहश्च मे नृवश्च मे धेनश्च मे जिन्नेन कल्पन्तं भाजाय स्वाहा प्रजाय स्वाहा प्रियाय स्वाहा कृतवे स्वाहा वसवे स्वाहा पदे स्वाहा धेन मुग्धा वैगुसिनाय स्वाहा विगुसिनाय अन्त्याय स्वाहा अन्त्याय स्वाहा भौमनाय स्वाहा भुवनस्पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा यन्ते राणिमित्रा
जत्ता श्रीमांजा ऊर्जेता प्रजानां त्वादित्याय आयुष्जिग्नेन कल्पतां प्राणो जिग्नेन कल्पतां गोचक्षुर जिग्नेन कल्पतां गोस्तोत्रं जिग्नेन कल्पतां वाक् जिग्नेन कल्पतां मनो जिग्नेन कल्पतां आत्मा जिग्नेन कल्पतां गो ब्रह्म जिग्नेन कल्पतां ज्योति जिग्नेन कल्पतां गो स्व जिग्नेन कल्पतां कृष्ण जिग्नेन कल्पतां जिज्ञो जिग्नेन कल्पतां निस्रोमस्य जजश रेखं सामृतं च रतं च स्वादेवा अग्ना आमामृताः अभूम प्रजापते प्रजा अभूमविष्टे स्वाहा हरि ओं मारीचं वाचं प्रपद्ये मनोजजुः प्रपद्ये श्याम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहोजो मयि प्राणापानो जन्मे छिद्रं चक्षुषा दिश्य वरिसे वरित्रनामा बृहस्पति मे दधातु सन्नो भुवनस्य स्वस्तिः ओं भूर्भुवः स्वाहा ओम कया निशिद्रा भोजोति सदा विधासका कया सचिष्टया वृता कया स्तोस्त्यो मदा नाम मगु हिष्टो मसंधसः दृष्टाजिता जे जे वसु अभिकुला सकीनां मलिता जरित्रामा सतं भवस्य सुद्भिः कया स्तन्नो उद्या प्रसन्नते दृश्या कया स्तोत्रभ्य आभारो आभारः मित्रो सस्य राजतिः सन्नो असुधिपदे सञ्चतुपदे सन्नो मित्रः सन्नो वरुणः सन्नो भोर्जामः सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुर्गमः सन्नो वातापोता गुसन्नस्तपुत्सुर्जः सन्नः कृग्निन्देव पर्जन्यो अभिवर्गतो अहानिशं भवन्तु सग्गु नः सग्गुरात्रि प्रतिः दीयतां सन्न इन्द्राग्नि भवतामोभिः सन्न इन्द्र वरुणारातव्या सन्न इन्द्र पूष्णौ वाजस्तौ सतौ स्वामिन्द्रो सोमाय शुभिताय संजोः सन्नो देवीरभिष्टयापो भवन्तु वीतये संजोरभिश्रवन्तु नः शोना पृथिविनो भवानिक्षराणि वेसने जचानः सर्वसप्रदाः आपो हिष्टामयो भोस्तान ऊर्जे दधातना महेरणाय जिसते यो वः शिवतमोरस्य शवाजयते हनः उसतीर्यो मातरः तस्मा अरंगमामभोज्याय छयाय जन्मथा आभोजन्यथा जनः देवो शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृगो हमामित्रः चक्षुषा सर्वाणि भूतानि समीक्षन्तां चक्षुषा सर्वाणि भूतानि समीक्ष्य तस्य चक्षुषा समीक्षामहे धृते दृगो हमाजोक्ते संसृजिभ्या संजोक्ते संसृजिभ्या सम्मानस्ते हर्षे शौचिके अन्यास्ते अन्यास्ते अस्मन्निपत्तुतः पावको अशमभ्या शिवो भव नमस्ते अस्तु विद्युते नमस्ते तन्नैतवे नमस्ते भगवन् नस्तु यतः स्वासमीहसे यतो यतः समीहसे ततो नो अभयं कुरु वयन्नः पशुभ्यः सुमित्यान आपो कयः सन्तु द्रुम्यस्त सन्तुजो स्मान् दृष्टि तच्चक्षुर्दिग्मः तच्चक्षुर्देवहितं पुरस्ता चक्रमुच्चर तप्स्येम सरधा सतञ्जीवेन सरधा सतगुरुषड्याम सरधा सतं प्रभवाम सरधा सतमदीनां श्याम सरधा सतं भूयश्च सरधा सतात् हरिः ओं स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः भूगा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पति दधातु ओं वयः पृथिव्यां वयो कलिगो वय दिव्यन्तरिक्षे वयोधाः विश्रुतिः प्रतिशासन्तु मह्यम् ओं विष्णोरराजं विष्णोः सृप्ते स विष्णोः शिरसि विष्णो ध्रुवसि वैष्णवसि विष्णुत्वा ओं मा अग्निदेवता पातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता ओं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भविष्यमां भवत् भवाय नमः वामदेवाय नमो ज्येष्ठाय नमो रुद्राय नमः कालाय नमः कल्विकरणाय नमो वल्विकरणाय नमो बलाय नमो वल्पतनाय नमः सर्वभूतनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईशाना सर्वविद्यानां ईश्वरा सर्वभूतानां ब्रह्मादिपति ब्रह्मोदिपति ब्रह्मास्तु सदाशिवो मा ओं शिवो नामः शिशोदिते पिता नमस्ते अस्तु माहि गोंसेः निवर्तयाम्यायुके नाद्याय प्रजननाय राय स्वोकाय सुप्रजास्त्वाय सुविच्चाय ओं विस्मानि देव सवितुरितानि परासुव चिद्भद्रं तन्नः शुभ ओं देवो शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ॐ सर्वेषां वा एकवेदा नाग्गुरसो यत्सां सर्वेषां मे वैन वेदा नग्गुरसेन विकिञ्चति ॐ शान्तिः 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 सुशान्तिरभवतु
सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकाल ओंकारामलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुवन्दे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कुसुमेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठे नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति।